पुनरेकवारं मङ्गलाचरणं कृत्वा अग्रे गच्छामः। मङ्गलपद्यं केवलं वदामः। लक्ष्मीं तनोतु नितरामितरानपेक्षम् अङ्घ्रिद्वयं निगमशाखिशिखाप्रवालम् हैरम्बमम्बुरुहडम्बरचौर्यनिघ्नम् विघ्नाद्रिभेदशतधारधुरन्धरं नः। अन्यान् त्रीन् श्लोकान् अपि एकवारं वदामः, अभ्यासः भवति। उच्चैर्गतिर्जगति सिद्ध्यति धर्मतश्चेत् तस्य प्रमाचवचनैः कृतकेतरैश्चेत् तेषां प्रकाशनदशा च महीसुरैश्चेत् तानन्तरेण निपतेत् क्व नु मत्प्रणामः। गद्यानुबन्धरसमिश्रितपद्यसूक्तिः हृद्या हि वाद्यकलया कलितेव गीतिः तस्माद्दधातु कविमार्गजुषां सुखाय चम्पूप्रबन्धरचनां रसनामदीया वाल्मीकिगीतरघुपुङ्गवकीर्तिलेशैः तृप्तिं करोमि कथमप्यधुना बुधानाम् गङ्गाजलैर्भुवि भगीरथयत्नलब्धैः किं तर्पणं न विदधाति नरः पितॄणाम्। एतावदुक्त्वा इदानीं साक्षात् कथायाः आरम्भमेव करोति भोजराजः। वाचं निशम्य भगवान् स तु नारदस्य प्राचेतसः प्रवचसाम् प्रथमः कवीनां माध्यन्दिनाय नियमाय महर्षिसेव्यां पुण्यामवाप तमसां निहन्त्रीं। वाचं निशम्य भगवान् सः तु नारदस्य प्राचेतसः, तत्र प्राचेतस्यैव दृश्यते, मुद्रणदोषः से नास्ति, प्राचेतसः प्रवचसां प्रथमः कवीनां माध्यन्दिनाय नियमाय महर्षिसेव्यां पुण्याम् अवाप तमसां निहन्त्रीम्। वस्तुतः एषा कथा या आरभ्यते तत्पूर्वं काचित् कथा अस्ति, किञ्चित् संक्षेपेण वदामि। वाल्मीकिः पूर्वं सः व्याधः आसीत्, लुण्ठनं करोति स्म इत्यादि। अनन्तरं तत्र केपि ऋषयः आगतवन्तः। अनन्तरं अन्ततो गत्वा सः ऋषिः जातः, तपः आचरितवान्, तस्य शरीरे सर्वत्र वल्मीकाः उत्पन्नाः अभवन्, ततः निर्गतः, तदर्थं वाल्मीकिः इति नाम अभवत् इत्यादि वयं कथां जानीमः। एकस्मिन् दिने वाल्मीकेः आश्रमं प्रति नारदः आगतवान्। नारदः आगत्य वाल्मीकिं दृष्ट्वा भवता एकं कार्यं करणीयं। किं कार्यं करणीयम् इति चेत् रामायणं रचनीयं, भगवतः श्रीरामस्य कथा रचनीया इति नारदः उक्त्वा गतवान्। तावती कथा समाप्ता अस्ति। नारदः आगत्य वचनानि उक्त्वा गतवान्। कानि वचनानि? भवता रामायणं रचनीयम् इति विषयम् उक्त्वा गतवान्। एतावत् समाप्तमस्ति। तद् अत्र न लिखति सः, ततः अग्रे उक्तवान् किल, संक्षेपीकरणं संक्षिप्य उक्तवान् अस्ति। वाचं निशम्य भगवान् स तु नारदस्य। वाचं निशम्य, वचनं श्रुत्वा, निशामयति शृणोति इत्यर्थः, निशम्य इति भवति। वाचं निशम्य,
भगवान् भगवान् वाल्मीकिः भगवान् इति वाल्मीकेः विशेषणं भगवान् वाल्मीकिः नारदस्य वाचं निशम्य नारदस्य वचनं सर्वं श्रुतवान् रामायणं रचनीयम् इति नारदः उक्तवान् किं करोमि इति चिन्तितवान् तावता मध्याह्नसमयः जातः अस्ति एषः प्रातःकाले नारदः आगतवान् आसीत् आगत्य दीर्घं भाषणं कृतवान् रामायणं रचनीयम् इति सर्वम् उक्तवान् तावति काले मध्याह्नकालः सञ्जातः तदा किं करणीयं माध्यन्दिनः नियमः आचरणीयः सन्ध्यावन्दनं प्रातः मध्याह्ने त्रिसन्ध्या इत्युच्यते वस्तुतः त्रिषु कालेषु करणीयं वयं प्रथमम् एकं कालं त्यक्तवन्तः मध्याह्ने तु गृहे न भवामः एव अतः न शक्यते इति मध्याह्ने त्यक्तवन्तः अनन्तरं सायङ्काले पुनः कः करोति इति पर्याप्तं प्रातःकाले एकवारम् इति सायङ्कालं त्यक्तवन्तः इदानीं प्रातःकालमपि त्यजन्तः स्मः सामान्यतः किन्तु वस्तुतः त्रिसन्ध्या इति चेत् त्रिवारं करणीयं मध्याह्नेपि नियमः करणीयः आसीत् मध्याह्नकालः सन्निहितः अतः स माध्यन्दिनाय नियमाय कुत्र गतवान् तमसां गतवान् समीपे तमसा इति नदी आसीत् तमसां नदीं गतवान् इदानीं पश्यन्तु प्रथमवाक्यं भगवान् वाल्मीकिः सः नारदस्य वाचं निशम्य नारदस्य वचनं श्रुत्वा कः वाल्मीकिः इति चेत् प्राचेतसः वाल्मीकेः पितुः नाम प्रचेताः इति प्रचेतसः अपत्यं पुमान् प्राचेतसः प्रचेतसः अपत्यं पुमान् प्राचेतसः अतः प्राचेतसः इत्यस्य वाल्मीकिः इत्यर्थः प्राचेतसः सः प्रवचसां कवीनां प्रथमः सर्वेषां कवीनां प्रथमः कः इति चेत् वाल्मीकि आदिकाव्यं किमिति चेत् रामायणम् आदिकविः कः इति पृच्छामश्चेत् वाल्मीकिः सः केषां कवीनाम् इति चेत् प्रवचसां कवीनां प्रवचसः इत्युक्ते उत्कृष्टानि वचनानि येषां सन्ति तादृशाः कवयः प्रवचसां कवीनां प्रथमः प्रवचसां कवीनां प्रथमः नाम आदिकविः इत्यर्थः सो आदिकविः वाल्मीकिः कुत्र गतवान् इति चेत् माध्यन्दिनाय नियमाय मध्याह्नस्य यः नियमः अनुष्ठानं करणीयमस्ति तदर्थं माध्यन्दिनाय नियमाय सः तमसां गतवान् तमसा इति नद्याः नाम तमसा नदी आकारान्तस्त्रीलिङ्गः तमसा शब्दः तमसां सः गतवान् सा तमसा कीदृशी इति चेत् महर्षिसेव्या महर्षयः सर्वेपि अनुष्ठानादिकं कुत्र कर्तुं गच्छन्ति इति चेत् तमसा नदीं गच्छन्ति अतः महर्षिभिः सेव्या महर्षिसेव्या तमसा नदी अस्ति अतः महर्षिसेव्यां तमसां सः गतवान् पुनः विशेषणं वदति तमसा नदी कीदृशी चेत् पुण्यां पुण्यां तमसाम् अत्यन्तं पवित्रां तां नदीं कां नदीं तमसा नदीं पुण्यां तमसां सः गतवान् सः अवाप इत्यस्ति किल प्राप्तवान् पुनः एकं विशेषणं वदति भोजः पुण्याम् अवाप तमसां तमसां निहन्त्रीं पुनः एकवारं तमसाम् इति शब्दस्य प्रयोगं करोति अहम् उक्तवान् किल शब्दचमत्कारः इति अत्र सर्वत्र दृश्यते समानः शब्दः तमसां तमसाम् इति वदति प्रथमं यः तमसा शब्दः अस्ति आकारान्तस्त्रीलिङ्गः तमसा शब्दः गङ्गा गङ्गे गङ्गाः गङ्गाम् इति भवति तथा तमसाम् इत्यर्थः सा तमसा नदी कीदृशी अस्ति इति चेत् तमसां निहन्त्री द्वितीयवारं तमसाम् इति यदस्ति सकारान्त नपुंसकलिङ्ग तमस् शब्दः तमः तमसि तमांसि अज्ञानम् इत्यर्थः अज्ञानानां नाशिका तमसां निहन्त्री अज्ञानानां नाशिनी इत्यर्थः तमसाम् इत्यस्य तमसां निहन्त्री इत्यस्य अतः तमसां गतवान् कीदृशीं तमसाम् इति चेत् तमसां निहन्त्रीं तमसां सः अवाप
किमर्थम् अवाप इति चेत् माध्यन्दिनाय नियमाय। पुनः विशेषणं किमिति चेत् महर्षिसेव्यां पुण्यां तमसां सः अवाप इति तात्पर्यम्। इदानीम् एकवारम् अन्वयं पश्यामः। कथम् अन्वयः भवति चेत् सः तु, सः नाम कः इति चेत् प्राचेतसः, भगवान् प्राचेतसः। भगवान् इति प्रथमपङ्क्तौ अस्ति, प्राचेतसः इति द्वितीयपङ्क्तौ अस्ति। भगवान् प्राचेतसः नारदस्य वाचं निशम्य, पुनः तदेव प्रवचसां कवीनां प्रथमः सः प्राचेतसः इति वक्तुं शक्यते। सः नारदस्य वाचं निशम्य माध्यन्दिनाय नियमाय महर्षिसेव्यां पुण्यां तमसां निहन्त्रीं तमसाम् अवाप। अवाप प्राप्तवान्, गतवान् इत्यर्थः। कां गतवान्? नदीं गतवान्। कां नदीं? तमसां गतवान्। तमसां प्राप्तवान् द्वितीयविभक्तिं वदामः। तमसाम् आप्नोत्, प्राप्नोत्, अवाप। कां तमसां? तमसां निहन्त्रीम्, अज्ञानानां नाशिनीं तमसा नदीं सः गतवान्। तमसा नद्यां स्नानं करोति चेत् केवलं शरीरशुद्धिः न, मनः अपि शुद्धं भवति। तादृशी अस्ति। अतः तां तमसां नदीं सः अवाप, प्राप्तवान् इत्यर्थः। ज्ञातः? तमसाम् इति शब्दद्वयमस्ति। शब्दः समानः किन्तु तस्य भिन्नता अस्ति। एकत्र तमसां नाम आकारान्तस्त्रीलिङ्गशब्दः, द्वितीया एकवचनं। द्वितीयम् उभयत्र तमसाम् इत्युक्ते सकारान्त नपुंसकलिङ्गः, षष्ठीविभक्ति बहुवचनं। तमसाम् इत्युच्यते। वदतु महोदय। निशम्य श्रुत्वा इत्यर्थः। श्रुत्वा, वाचं श्रुत्वा निशम्य। बहुत्र श्लेषः इत्युच्यते। श्लेषः नाम समानः शब्दः भवति, तस्य शब्दस्य अर्थः भिन्नः भिन्नः भवति प्रसङ्गानुसारं। पदविभागः एवं कृतः चेत् अन्यः अर्थः सिद्ध्यति। उदाहरणम् अत्रैव अस्ति, अनन्तरं पश्यामः अग्रे। इदानीम् एतावत् जानीमः, पर्याप्तं। वाल्मीकिः तमसा नदीं गतवान् इत्यर्थं जानीमः। एकवारं श्लोकं पठामः। वाचं निशम्य भगवान् स तु नारदस्य प्राचेतसः प्रवचसां प्रथमः कवीनां माध्यन्दिनाय नियमाय महर्षिसेव्यां पुण्यामवाप तमसां तमसां निहन्त्रीम्। पुल्लिङ्गशब्दः चेत् निहन्ता इति रूपं भवति। स्त्रीलिङ्गे निहन्त्री इति भवति, निहन्त्रीम् इति। सो एवं पञ्चपद्यानि उक्त्वा, गीतानि उक्त्वा मध्ये किञ्चित् वाद्यं भवतु इति गद्यम् इदानीं सः लिखति, गद्यं लिखन् अस्ति। गद्यमपि, भोजस्य गद्यमपि पद्यमिव पठनयोग्यम्। अतः गद्यमपि पठामि, सावधानं पठन्तु भवन्तः अपि। तत्र कञ्चन क्रौञ्चमिथुनादेकं पञ्चशरविद्धमपि व्याधेनानुविद्धं निध्यायतो बद्धानुकम्पस्य भगवतो वाल्मीकेः वदनारविन्दात् छन्दोमयी काचिदेवं निस्ससार सरस्वती। पदविभागं करोमि, पश्यन्तु। तत्र कञ्चन क्रौञ्चमिथुनात् एकं पञ्चशरविद्धम् अपि व्याधेन अनुविद्धं निध्यायतः बद्धानुकम्पस्य भगवतः वाल्मीकेः वदनारविन्दात् छन्दोमयी काचित् एवं निस्ससार सरस्वती। तत्र सः वाल्मीकिः तत्र गच्छति, तेन सह एकः शिष्यः भरद्वाजः इति एकः भवति, रामायणे अस्ति।
तत्र सपात्रं ददातु इत्यादि सर्वं वदति, वल्कलं ददातु इत्यादि। तावति काले पक्षिद्वयं तत्र आगच्छति, क्रौञ्चपक्षिद्वयं, क्रौञ्च जलकाकः इति कथयन्ति। क्रौञ्चमिथुनं तत्र आगतं। क्रौञ्चमिथुनं, मिथुनं नाम स्त्री अपि पुरुषोऽपि द्वयं, युगलं युगं, केवलं युगम् अथवा युगलम् इति उच्यते चेत् तत्र लिङ्गभेदः न ज्ञायते। मिथुनम् इति वदति चेत् एका स्त्री एकः पुमान् इत्येव अर्थः। अत्र इदानीं क्रौञ्चमिथुनं नाम एका क्रौञ्ची एकः क्रौञ्चः, तौ द्वौ तत्र आगतौ, क्रौञ्चमिथुनं तत्र आगतौ। तत्र क्रौञ्चमिथुनयोर्मध्ये एकः क्रौञ्चः, सः इदानीमेव पञ्चशरेण विद्धः अस्ति। पञ्चशरः नाम मन्मथः, पञ्चबाणः इत्युच्यते मन्मथः। सः मन्मथेन विद्धः अस्ति, नाम काममोहितः इत्यर्थः। पञ्चशरविद्धः सः अस्ति, मन्मथेन विद्धः सः अस्ति क्रौञ्चः। तं क्रौञ्चं, क्रौञ्चमिथुनात् एकं सः किं कृतवान्, कश्चन व्याधः इति चेत् अनुविद्धवान्। इदानीमेव मन्मथस्य बाणेन सः पीडितः अस्ति, सः तम् इदानीं व्याधः स्वस्य बाणेन अनुविद्धवान् अस्ति। विद्धवान् अनुविद्धवान्, एकः गच्छति इत्युक्ते अन्यः अनुगच्छति, तम् अनुसृत्य गच्छति। एवमेव इदानीं सः क्रौञ्चः विद्धः अस्ति, व्याधेन अनुविद्धः अस्ति। मन्मथपीडितम् एषः पुनः पीडयन् अस्ति स्वशरेण, अतः सः व्याधेन अनुविद्धः अस्ति। वाल्मीकिः पश्यन्नासीत्, तावति काले क्रौञ्चौ आगतौ, तावता यदा आनन्देन तौ सल्लपन्तौ आस्तां, तदा एकः व्याधः समीपमागत्य बाणप्रयोगं कृतवान्। तदा क्रौञ्चः यः आसीत् सः पतितः अभवत्, मृतः अभवत्। तं निध्यायतः, पश्यतः, एकैकस्य शब्दस्य अर्थं पुनः वदामि। तदा वाल्मीकेः अन्तरङ्गे किं सञ्जातम् इति चेत् अनुकम्पा उत्पन्ना, करुणा उत्पन्ना अभवत्। वाल्मीकेः अन्तरङ्गे करुणा उत्पन्ना अभवत्। तदा यदा तत् दृश्यं वाल्मीकिः दृष्टवान्, अनुक्षणं तस्य मुखात् एकं वचनं निर्गतम्। एवं वदामि इति सङ्कल्पं सः न कृतवान्। अहम् एवं वदामि, अत्र एकं श्लोकः भवेत्, तत्र एतावन्ति अक्षराणि भवेयुः, सर्वं किमपि सः चिन्तनमेव न कृतवान्। तस्य हृदयात्, तस्य मुखात् एकं वाक्यं स्वयमेव निःसृतं। तद् कविः वदति, पश्यन्तु। तत्र नाम कुत्र, तमसा नदीतीरे, तमसां गतवान् किल, तत्र कञ्चन क्रौञ्चमिथुनात् एकं, क्रौञ्चमिथुनम् आसीत्, तयोर्मध्ये एकं नाम पुमांसं पक्षिणम् इत्यर्थः। एकं कञ्चन पञ्चशरविद्धमपि मन्मथविद्धमपि नाम मन्मथाविष्टं काममोहितम् इत्यर्थः। तं व्याधेन अनुविद्धं, व्याधेन पुनः तस्य अनुवेधनं कृतमस्ति। तादृशं निध्यायतः, पश्यतः इत्यर्थः। निध्यायति, पश्यति इत्यर्थः। पश्यतः इत्युक्ते अत्यन्तं कुतूहलेन पश्यतः। बद्धानुकम्पस्य, अनुकम्पः तस्य अन्तरङ्गे बद्धः जातः, उत्पन्नः जातः। बद्धानुकम्पस्य, उत्पन्नकरुणस्य, तस्य अन्तरङ्गे करुणा उत्पन्ना अभवत्। तादृशस्य भगवतः वाल्मीकेः वदनारविन्दात्, वदनकमलात्, मुखकमलात्, वदनारविन्दात् एवम् एका सरस्वती निःससार। सरस्वती बहिरागतवती। का सा सरस्वती इति चेत् छन्दोमयी। तत्र किञ्चन छन्दः अस्ति, अनुष्टुप् छन्दः इति वयं यद्वदामः, अनुष्टुप् छन्दसः प्रथमं पद्यम् इदमेव। छन्दोमयी एवं काचित् सरस्वती, सा निःससार, बहिरागतवती निःससार। एवं वदामि इति वाल्मीकिः चिन्तनमपि न कृतवान्। वस्तुतः एतद् यदा दृष्टवान्, तस्य मनसि किमुत्पन्नम्, अत्यन्तं करुणा उत्पन्ना। करुणा उत्पन्ना। एतादृशं कार्यं कः कृतवान्, व्याधः कृतवान्। अतः व्याधस्य विषये कोपः उत्पन्नः। अतः तस्य मुखात् वाक्यं निःसृतं स्वयमेव। वस्तुतः इदं वाक्यं
व्याधमुद्दिश्य शापरूपं वाक्यम् एतत्। वयम् अकस्मात् अत्यन्तकरुणपरिस्थितिं पश्यामश्चेत् एतस्य कारणीभूतः यः अस्ति सः म्रियताम् इति वयं शापं कुर्मः किल कदाचित्। तथा यदा दृष्टवान् एतस्य मुखात् काचित् वाणी सरस्वती निस्ससार, सा छन्दोमयी आसीत्, तादृशी वाणी निःसृता अभवत्। अत्र अस्मिन् गद्यभागे कोऽपि शब्दः अज्ञातः अस्ति वा? क्रौञ्चमिथुनात् एकं पञ्चशरविद्धमपि, पञ्चशरः मन्मथः पञ्चबाणः, व्याधेन अनुविद्धं निध्यायतः नाम पश्यतः, बद्धानुकम्पस्य उत्पन्नकरुणस्य, भगवतः वाल्मीकेः वदनारविन्दात् मुखकमलात् काचित् एवं निस्ससार निर्गतवती निःसृतवती का सरस्वती वाणी इत्यर्थः। जातं? पृच्छतु भगिनि। व्याधेन अनुविद्धा इत्युक्ते इदानीम् एकवारं ताडितमस्ति, इदानीम् अहं पुनः करोमि चेत् अनुताडनं करोमि। तथा इदानीं सः पक्षी अस्ति किल कौञ्चः, तदुपरि एकवारं बाणप्रयोगः जातः अस्ति। कः बाणं प्रयुक्तवान्? मन्मथः बाणं प्रयुक्तवान्। इत्युक्ते सः क्रौञ्च्याम् आसक्तः अस्ति, एकवारं पञ्चशरेण विद्धः अस्ति, मन्मथेन विद्धः अस्ति। इदानीं व्याघ्रः अनुवेदनं कृतवान्, अनुसृत्य पुनरपि वेदनं कृतवान्। इत्युक्ते व्याधः साक्षात् बाणं प्रयुक्तवान्, मन्मथबाणप्रयोगः जातः इत्युक्ते क्रौञ्च्यां सः आसक्तः आसीत्, व्याधः तमनुसृत्य बाणं प्रयुक्तवान् इत्यर्थः। अन्ये सर्वे शब्दाः ज्ञाताः? अग्रे पद्यम्। इदानीं सः तस्य मुखात् का सरस्वती निःससार इति पश्यामः। मा निषाद प्रतिष्ठां त्वम् अगमशाश्वती समाः, यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम्। मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वतीः समाः, यत् क्रौञ्चमिथुनात् एकम् अवधीः काममोहितम्। वस्तुतः वाल्मीकेः मुखारविन्दात् आगतं तु शापवाक्यमेव एतत्। किमिति इति चेत् सः इदानीं निषादम् उद्दिश्य वदन् अस्ति। निषादः व्याधः, अतः सम्बोधनं निषाद, मा निषाद इत्यस्ति किल। निषाद, हे निषाद, हे व्याध, त्वं प्रतिष्ठां मा अगमः, प्रतिष्ठां न प्राप्नोतु, भवतः उत्कर्षं न प्राप्नोतु। इतः परं भवतः भवति चेत् अपकर्षः एव, उत्कर्षः मा भवतु। प्रतिष्ठां मा अगमः न प्राप्नोतु। कियत् कालपर्यन्तम् इति चेत् शाश्वतीः समाः। समा शब्दस्य वर्षम् इत्यर्थः। वर्षम् इत्यस्य किल आयनः, अबुधः, वर्षम् इत्यादिषु वर्षम् इत्यर्थे समा इति शब्दः आकारान्तस्त्रीलिङ्गशब्दः। पञ्चवर्षाणि कार्यं करोमि, अहं पञ्चसमाः कार्यं करोमि, वर्षाणि इत्यर्थः। समाः, कति समाः इति चेत् शाश्वतीः समाः। बहुकालं, शाश्वतं नाम निरन्तरं, बहुकालं यावत् उत्कर्षं न प्राप्नोतु। व्याधः एतादृशम् अकार्यं कृतवान् अस्ति, अतः शापं वदन् अस्ति, हे निषाद, त्वं शाश्वतीः समाः नाम बहूनि वर्षाणि यावत् प्रतिष्ठां मा अगमः, उत्कर्षं न प्राप्नोतु। किमर्थम् इति चेत् यत्, यस्मात् कारणात्। किम् अकार्यं कृतवान् अस्ति इति चेत् क्रौञ्चमिथुनात्। क्रौञ्चमिथुनम् आसीत्, स्त्री च पुमान् च मिथुनम् आसीत्, तन्मध्ये एकं क्रौञ्चमिथुनात् एकं काममोहितम् अवधीः। यः काममोहितः आसीत् तं क्रौञ्चं भवान् मारितवान् अस्ति। यस्मात् कारणात् एकं क्रौञ्चं मारितवान् अस्ति, तस्मात् कारणात् इतः बहूनि वर्षाणि यावत् भवान् उत्कर्षमेव न प्राप्नोतु, म्रियतामिति तात्पर्यम्। अतः भवान् इतः परं मा जीवतु इति तात्पर्यम्। उत्कर्षं न प्राप्नोतु इति शापरूपं वचनं तस्य मुखात् निर्गतम्। तर्हि अन्वयः एवं भवति,
ಹೇ ನಿಷಾದ ತ್ವಂ ಶಾಶ್ವತೀಹಿ ಸಮಾಹ ಪ್ರತಿಷ್ಠಾಂ ಮಾ ಅಗಮಃ ಯತ್ ಯಸ್ಮಾತ್ ಕಾರಣಾತ್ ಕ್ರೌಂಚ ಮಿಥುನಾತ್ ಕಾಮಮೋಹಿತಂ ಏಕಂ ಅವಧೀಹಿ ಅವಧೀಹಿ ನಾಮ ಮಾರಿತವಾನ್ ಬಾಣಪ್ರಯೋಗಂ ಕೃತ್ವಾ ಮಾರಿತವಾನ್ ಕಿಲ ಕ್ರೌಂಚಃ ಅಧಃ ಪತಿತ್ವಾ ಮೃತಃ ಭವತ್ ಯಸ್ಮಾತ್ ಕಾರಣಾತ್ ಏಕಂ ಕ್ರೌಂಚ ಪಕ್ಷಿಣಂ ಭವಾನ್ ಮಾರಿತವಾನ್ ತಸ್ಮಾತ್ ಕಾರಣಾತ್ ಇತಃ ಬಹೂನಿ ವರ್ಷಾಣಿ ಯಾವತ್ ಉತ್ಕರ್ಷಂ ನ ಪ್ರಾಪ್ನೋತು ಇತಿ ತಾತ್ಪರ್ಯ. ಶಾಶ್ವತೀಃ ನಾಮ ವಿಶೇಷಣಂ ಸಮಾಹ ಇತ್ಯಸ್ಯ ವಿಶೇಷಣಂ ಏತದ್ ಶಾಶ್ವತಾನಿ ದಿನಾನಿ ಇತಿ ವಕ್ತುಂ ಶಕ್ಯತೆ. ಇದಾनीम् अत्र समाह इति आकारान्त स्त्रीलिङ्ग शब्दस्य द्वितीया विभक्ति बहुवचनं विशेषणमपि द्वितीया विभक्तौ बहुवचनं भवेत् द्वितीया विभक्ति अतः शाश्वतीः समाह शाश्वती शाश्वत्यौ शाश्वत्यः शाश्वतीं शाश्वत्यौ शाश्वतीः नलिनीं नलिन्यौ नलिनीः यथा द्विवचन द्वितीया विभक्ति बहुवचनम् उच्यते शाश्वतीः इति द्वितीया विभक्ति बहुवचनरूपम्. शाश्वतीः समाह उत्कर्षं न प्राप्नोतु. प्रश्न अस्ति वा? अगमः मा अगमः न प्राप्नोतु न प्राप्नोतु इत्यर्थः. मा अगमः निषाद निषाद नाम व्याध हंटर इत्युच्यते किल तस्य हे निषाद संबोधन न क्रियापदमेव तत् त्वम् अगमः अत्र मा अगमः इति अत्र अगमत् लुङ्लकारः भवति अगमः. प्रश्न मारितवान् मारितवान् अवधीः मारितवान् हतवान् मारितवान् मारितवान् इत्यर्थः भूतकाल भूतकाल अवधीत् इत्युच्यते त्वम् अवधीः त्वम् अवधीः अवधीः न सः अवधीः एषः अवधीः न अवधीत् इति क्रियापदं तस्य मध्यमपुरुषे अवधीः इति रूपं. कालः इत्यर्थे अवधीः ह्रस्वः सुबन्तम् एतत् तिङन्तम् अस्ति भेदः अस्ति. हतवान् इत्यर्थः. महोदय संशयः परिहृतः. अवधिः इति न टैम् इत्यर्थे वयम् अवधि प्रथमकालावधिः इति सः अवधिः न अन्यत् क्रियापदम् अवधीत् मारितवान् इत्यर्थः. तत्र त्वम् इति वदति त्वम् अवधीः इति भवति. भवान् अस्ति चेत् भवान् अवधीत् इति भवति. त्वम् अवधीः इति रूपं भवति. ज्ञातम् एतावत् ज्ञातम् एकवारं पठतु. मा निषाद प्रतिष्ठां त्वम् अगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम्. पुनः गद्यम्. तदनु समयोचितकृत्यम् निर्वर्त्य स्वाश्रमं प्रति गतवती भगवती वाल्मीकौ. तदनु नाम तदनन्तरं समयोचितकृत्यं तस्मिन् समये उचितं कृत्यं. कदा गतवान्? मध्याह्ने गतवान्. किन्निमर्थं गतवान्? किन्निमित्तं? माध्यन्दिननियमाय गतवान् आसीत्. अतः मध्याह्नसन्ध्यावन्दनं करणीयमस्ति. तद् समयोचितं कृत्यं. तस्मिन् समये यद् उचितं कृत्यमस्ति तद् कृत्यं कार्यं समयोचितकृत्यं निर्वर्त्य समाप्य समयोचितकृत्यं समाप्य स्वाश्रमं प्रति आगतवान्. स्वाश्रमं प्रति गतवान् सः. तदा गतवती भगवती वाल्मीकौ. एषः प्रयोगः सत्सप्तमी प्रयोगः इत्युच्यते. श्रुतवन्तः वा? इत्युक्ते क्रियाद्वयं भवति. द्वितीया क्रिया कदा प्रवृत्ता इति पृच्छति चेत् प्रथमां क्रियां दर्शयति तस्मिन् काले इति. यदा अहम् उत्थितवान् तदा कोऽपि आगतवान् इति वक्तव्यं. तदा मयि उत्तिष्ठति सः आगतः.
सः कदा आगतवान् इति पृच्छति चेत् मयि उत्तिष्ठति, अहं यदा उत्तिष्ठन् आसं तदा किं वदामः, मयि सप्तमी विभक्ति प्रयोगः क्रियते, मयि उत्तिष्ठति सः आगतवान्। इदानीं वाल्मीकेः विषये वदन् अस्ति, वाल्मीकिः यदा आश्रमं प्रति गतवान् तदा अग्रिमपद्ये ब्रह्मा आगतवान् इत्यस्ति। ब्रह्मा कदा आगतवान् इति चेत् भगवान् वाल्मीकिः यदा आश्रमं गतवान्। भगवान् वाल्मीकिः इत्यस्य सप्तमी विभक्ति प्रयुक्ता अस्ति, भगवती वाल्मीकौ आश्रमं गतवती, वाक्यं न समाप्तं, गतवती भगवती वाल्मीकौ आश्रमं गतवती ब्रह्मा आगतवान् इति अग्रिमं पद्यम्। अग्रिमं पद्यं पठामः। वाणी विलासमपरत्र कृतोपलम्भम्, ओ दीर्घमभवत् वा, वाणी विलासमपरत्र कृतोपलम्भम् अम्भोजभूः असहमान इवाविरासीत् आभाति यत्कृतिः अनेकविध प्रपञ्च व्याजेन्द्रजाल विधिसाधकपिञ्छिकेव। पदविभागं करोमि। वाणीविलासम् अपरत्र कृतोपलम्भम् अम्भोजभूः असहमानः इव आविरासीत् आभाति यत्कृतिः अनेकविध प्रपंच व्याजेन्द्रजाल विधिसाधकपिञ्छिका इव। दीर्घः एकः शब्दः अस्ति, किन्तु समीचीनतया पठामश्चेत् आनन्दः भवति। इदानीं प्रथमं वदामि, शृण्वन्तु। इदानीं यदा वाल्मीकिः सन्ध्यावन्दनं सर्वं कृत्वा आश्रमं प्रति गतवान् तदा आश्रमं गतवती भगवती वाल्मीकौ। तत्र ब्रह्मा आविर्भूतः आसीत्, स्वयमेव ब्रह्मा तत्र आगतवान् अस्ति। किमर्थं? ब्रह्मा अनन्तरं सम्भाषणं करोति, सर्वं वदति, किन्तु कविः एकां कल्पनां करोति। किमिति चेत् इदानीं वाल्मीकेः मुखात् का आगतवती बहिः? सरस्वती आगता। सरस्वती का इति वदतु? ब्रह्मणः पत्नी अस्ति। अतः ब्रह्मणः पत्नी अन्यस्य पुरतः गत्वा विलासं कृतवती। अतः ब्रह्मणः कोपः आगतः इव इति वदति। तदर्थं न, तदर्थमिव वाणीविलासम् अपरत्र कृतोपलम्बम् अम्भोजभूः असहमानः इव। अन्यत्र अपरत्र, अन्यत्र इत्र अस्ति किल, कृतोपलम्बं वाणीविलासम्। कृतोपलम्बम् इति चेत् सम्प्राप्तम् इत्यर्थः। सम्प्राप्तं वाणीविलासं, सरस्वत्याः विलासम्। अन्यत्र सञ्जातं सरस्वत्याः विलासम् असहमानः इव अम्भोजभूः। अम्भोजभूः नाम कमलभूः नाम ब्रह्मा। चम्पूरामायणस्य एतद् वैशिष्ट्यमस्ति। ब्रह्मा इति वक्तुं पूर्वम् अन्यः शब्दः आगतः अस्ति कुत्रापि, तव इदानीं प्रथमः शब्दः इति चिन्तयतु। पुनः यदा ब्रह्मा इति वक्तव्यं भवति, एतं शब्दं सः न वदति, अन्यमेव शब्दं वदति। इन्द्रः इति वक्तुम् एकत्र इन्द्रः वदति, अन्यत्र शक्रः इति वदति, अन्यत्र अन्यान् शब्दान्, बहून् शब्दान् वदति। अम्भोजभूः नाम ब्रह्मा। ब्रह्मा इदानीं तत्र आविर्भूतः अभूत्। किमर्थमिति चेत् अपरत्र कृतोपलम्भं वाणीविलासम् असहमानः इव। कृतोपलम्भम् इत्यस्य अर्थं सम्प्राप्तम् इति लिखन्तु। सम्प्राप्तं वाणीविलासं, सरस्वत्याः विलासं। सरस्वती तस्य मुखात् आगतवती, वाणीविलासः जातः, तं वाणीविलासम् असहमानः इव सः अम्भोजभूः आविरासीत्। कीदृशः सः ब्रह्मा? तदर्थं कविः एकं विशेषणं योजयति, आभाति यत्कृतिः अनेकविध प्रपञ्च व्याजेन्द्रजाल विधिसाधकपिञ्छिकेव। शब्दः दीर्घः अस्ति, किन्तु अर्थः सरलः अस्ति, चिन्ता मा कुर्वन्तु। ब्रह्मा एकः इन्द्रजालिकः।
इन्द्रजालं दृष्टवन्तः भवन्तः इन्द्रजालं दृष्टवन्तः इन्द्रजालिकः किं करोति ऐन्द्रजालिकः कानिचित् कार्याणि बहुविधां सृष्टिं करोति इदानीं किमपि नास्ति तादृशं पुष्पं दर्शयति अन्यत् किञ्चित् काकनं दर्शयति सर्वं भिन्नं भिन्नं सर्वं दर्शयति कथं सः करोति इति चेत् तस्य हस्ते एकः दण्डः भवति तद्दण्डः आवश्यकः एव मन्त्रदण्डः दण्डः नास्ति चेत् दण्डं गृहीत्वा अब्रकदब्रा किमपि वदति सः अनन्तरं सिद्धं भवति मन्त्रदण्डः नास्ति चेत् सः निष्क्रियः भवति तथैव ब्रह्मणः हस्ते अपि एका पिञ्चिका अस्ति पिञ्चिका नाम पक्षः इत्यर्थः किं पक्षिणः पक्षः भवति किल किं वक्तव्यं गरि पिच्छ एव पिञ्छ नविल् फेदर् फेदर् पिञ्चिका अस्ति इत्युक्ते एषः ऐन्द्रजालिकः दण्डं न गृह्णाति ब्रह्मणः कृतिः ब्रह्मणः निर्मितिः कथमस्ति इति चेत् एक ऐन्द्रजालिकपिञ्चिका इव अस्ति तद् किं करोति इति चेत् यत् कृतिः यस्य ब्रह्मणः कृतिः अत्र कृतिः नाम क्रियाशक्तिः इत्यर्थः कृतिः क्रियाशक्तिः यस्य ब्रह्मणः क्रियाशक्तिः कीदृशी अस्ति इति चेत् अनेकविध प्रपञ्च व्याजेन्द्रजाल विधिसाधिकपिञ्चिका अनेकविधानां निर्माणं करोति सः अनेकविध प्रपञ्च भिन्न भिन्न प्रकारक प्रपञ्चानां निर्माणं करोति अनेकविध प्रपञ्चस्य प्रपञ्च व्याजेन इन्द्रजालं करोति व्याजः इत्यस्य किं मिषः कन्नडभाषायां नेप इति वक्तव्यं कः शब्दः वक्तव्यः छलम् अनेन प्रकारेण एतेन प्रकारेण नाना किम् अनेकविधप्रपञ्चस्य व्याजेन एतेन व्याजेन इन्द्रजालं करोति वस्तुतः इन्द्रजालं करोति कथम् इति चेत् भिन्नभिन्नप्रपञ्चानां निर्माणं करोति इति व्याजेन सह इन्द्रजालं करोति तस्य शब्दस्य व्याजः इत्यर्थः आङ्ग्लभाषायां कः शब्दः वक्तव्यः मया न ज्ञायते एवं वा रीसन् कारणम् इत्यपि न स्यात् अहं सम्यक् न जानामि मेबि इति चिन्तयामि निमित्तमपि न भ्रमः एव भवितुमर्हति प्रपञ्चं करोमि इति कृत्वा इन्द्रजालं करोति प्रपञ्चरूपेण इन्द्रजालेन इति रूपम् इत्यर्थं ग्रहीतुं शक्यते अनेकविधप्रपञ्चरूपम् इन्द्रजालविधिं करोति तादृश इन्द्रजालविधिसाधिका पिञ्चिका का इति चेत् ब्रह्मणः क्रियाशक्तिः इत्युक्ते सकलविधप्रपञ्चस्य निर्माता ब्रह्मा इत्यर्थः यस्य ब्रह्मणः क्रियाशक्तिः सकलविधस्य प्रपञ्चस्य निर्माणं कर्तुं शक्नोति सः ब्रह्मा आविरासीत् इत्यर्थः तावदेव अर्थं गृह्णन्तु यत् आभाति यत्कृतिरनेकविधप्रपञ्च व्याजेन्द्रजालविधिसाधकपिञ्चिकेव यस्य ब्रह्मणः क्रियाशक्तिः सकलविधमपि प्रपञ्चं निर्मातुं शक्नोति सः ब्रह्मा तत्र आविर्भूतः आसीत् आविरासीत् आविर्बभूव आविरासीत् सः आविर्भूतः आसीत् इत्यर्थः अन्वयं वदामि अपरत्र कृतोपलम्भं वाणीविलासम् असहमानः इव अम्भोजभूः आविरासीत् यत्कृतिः अनेकविधप्रपञ्च व्याजेन्द्रजालविधिसाधकपिञ्चिका इव आभाति आभाति शोभते यस्य ब्रह्मणः क्रियाशक्तिः एवम् आभाति सोऽयं ब्रह्मा आविरासीत् इति तत्र अन्वयः ज्ञातम् आविरासीत् आविर्बभूव आविर्भूतः इति शब्दं श्रुतवती वा ब्रह्मा आविर्भूतः अन्तर्धानः भवति इत्युच्यते आविर्भूतः प्रत्यक्षः भवति इत्यर्थः आविर्भूतः आविरासीत् यत्कृति यस्य कृतिः ब्रह्मणः विशेषणं यत्कृतिः नाम यस्य कृतिः एवमस्ति सोऽयं ब्रह्मा आविरभूत् यत्कृतिः नाम यस्य ब्रह्मणः कृतिः एषा कृतेः विशेषणं पिञ्चिका इव अस्ति ब्रह्मणः विशेषणं सः ब्रह्मा यस्य कृतिः एवमस्ति सः ब्रह्मा उपस्थितः अभूत् इत्यर्थः ज्ञातं वा एकवारं श्लोकं पठामः सावधानं वाणीविलासमपरत्र कृतोपलम्भम्
ಅಂಭೋಜಭೂರಸಃ ಮಾನ ಇವಾವಿರಾಸೀತ್ ಆಭಾತಿ ಯತ್ಕೃತಿರನೇಕವಿಧ ಪ್ರಪಂಚ ವ್ಯಾಜೇಂದ್ರಜಾಲ ವಿಧಿ ಸಾಧಕ ಪಿಂಚಿಕೇವ. कोऽपि प्रश्नः अस्ति? इन्द्रजालविधिं साधयति. इन्द्रजालविधिः का साधयति इति चेत् एषा पिञ्चिका साधयति. सत्यं, किन्तु ब्रह्मणः विशेषणम् इत्युक्ते ब्रह्म इति न वदति. पिञ्चिका इव का अस्ति? ब्रह्मणः कृतिः. कृतिः नाम क्रियाशक्तिः. ब्रह्मणः क्रियाशक्तिः अनेकविध प्रपंच व्याज इंद्रजाल विधि साधिका अस्ति. साधिका पिञ्चिका अस्ति. आम् सत्यं, तस्य कृतिरेव यत्कृतिः इत्यस्ति किल. यत्कृतिः एवं पिञ्चिका इव अस्ति, सः ब्रह्म. अपरत्र अन्यत्र अपरत्र कृतोपलम्बं सम्प्राप्तम् इत्यर्थः. आगतवान् अस्ति, सरस्वती आगतवती अस्ति, सम्प्राप्ता अस्ति, तद् असहमानः इव सः आविरासीत्. असहमानः इव सोढुं न शक्नोति. असहमानः, इदानीं बहुवृष्टिः अस्ति, तथापि अत्र घर्मः अस्ति, वयं घर्मम् असहमानाः व्यजनं चालयामः. असहमानाः सोढुं न शक्नुमः. असहमानाः शानच प्रत्ययान्तं रूपं सहते सहमानः इति भवति. असहमानः. यच्छामः पुनः गद्यं पठामः किञ्चित्. ततः परमहर्षेण महर्षिणा विधिवदभ्यर्चितः परमेष्ठी मध्यलोकेऽपि स्ववृत्तं प्रकाशयितुं किल भवन्तमेव उपतिष्ठमानयानया भारत्या रामचरितं यथा श्रुतं व्याक्रियतामिति व्याहृत्यान्तरधात्. पदविभागं करोमि. ततः परमहर्षेण महर्षिणा विधिवत् अभ्यर्चितः परमेष्ठी मध्यलोके अपि स्ववृत्तं प्रकाशयितुं किल भवन्तम् एव उपतिष्ठमानया अनया भारत्या रामचरितं यथा श्रुतं व्याक्रियताम् इति व्याहृत्य अन्तरधात्. इदानीं पूर्वतनपद्ये उक्तमस्ति, स्वस्य पत्नी अन्यस्य पुरतः नृत्यं कृतवती इति ब्रह्मस्य कोपः आगतः इव इति लिखितान् अस्ति. न, कोपः न आगतः. सः आनन्देनैव आगतवान्, बुद्ध्या एव आगतवान्. तं दृष्ट्वा वाल्मीकिः अतीव सन्तुष्टः अभवत्. परमहर्षेण महर्षिणा ब्रह्मणः दर्शनं भवेत् इति सर्वे तपः आचरन्ति. इदानीं स्वस्य आश्रमे पुरतः ब्रह्मा प्रत्यक्षः अस्ति. अतः ब्रह्मणः एतस्य वाल्मीकेः परमहर्षः जातः. अतः परमहर्षेण महर्षिणा सः किं कृतवान्? विधिवत् पूजां कृतवान्. विधिवत् अभ्यर्चितः, पूजितः. ब्रह्मा विधिवत् पूजितः अभवत्. पूजां कः कृतवान्? वाल्मीकिः कृतवान्. अतः वाल्मीकिना विधिवत् अभ्यर्चितः कः? परमेष्ठी. ब्रह्मा इत्युक्ते पूर्वं कः शब्दः अस्ति? अम्भोजभूः इति शब्दः अस्ति. इदानीं कः शब्दः अस्ति? परमेष्ठी. परमेष्ठी पितामहः अमरकोशे अस्ति. अतः परमेष्ठी नाम ब्रह्मा इत्यर्थः. सः ब्रह्मा, सः उक्तवान् मम पत्नी भवतः मुखे किमर्थम् आगतवती इति चेत् सा सरस्वती स्वस्य महिमानम्, इदानीम् एतावत्पर्यन्तं सरस्वत्याः महिमा स्वर्गे लोके सर्वत्र प्रसिद्धः अस्ति. तद् मध्यमलोके नाम भूलोकेऽपि सरस्वत्याः महिमा प्रकाशितः भवतु इति सा इच्छति. तदर्थं कस्यचित् जनस्य आश्रयणं करणीयं.
कस्य आश्रयणं करोमि इति चिन्तयित्वा वाल्मीकेः आश्रयणं करोमि इति चिन्तयित्वा भवतः समीपम् आगतवती। अतः सः वदन् अस्ति मध्यलोके अपि, मध्यलोकः पृथ्वीलोकः, अस्मिन् स्वर्गमर्त्यपाताल इत्यस्ति किल, मध्यमलोकः नाम पृथ्वीलोकः, भूलोकः, भूलोकेपि स्ववृत्तं, स्वस्य वृत्तं चरित्रम् इत्यर्थः, स्ववृत्तं प्रकाशयितुं भवन्तमेव उपतिष्ठमाना अस्ति, भवन्तम् आगता अस्ति, भवन्तं सङ्गता अस्ति। सरस्वती भवन्तमेव उपस्थितवती अस्ति, भवतः समीपम् आगतवती अस्ति। किमर्थम् इति चेत् स्वकीयं वृत्तं भूलोके अपि प्रकाशयितुम् इच्छति। अतः स्ववृत्तं मध्यलोकेऽपि प्रकाशयितुं तदर्थं भवन्तम् उपतिष्ठते सा। तया उपतिष्ठमानया अनया, उपतिष्ठते इति शब्दः, तस्य शानजन्तं रूपम् उपतिष्ठमाना इति रूपम्। उपतिष्ठमानया तृतीया विभक्ति एकवचनम्। उपतिष्ठमानया अनया सरस्वत्या भारत्या, तदपि केन प्रकारेण आगता अस्ति सा, छन्दोमयी वाणी किल, अतः तेन प्रकारेणैव तया वाण्या अनया भारत्या रामचरितं व्याक्रियताम्, रामचरितं निर्मीयताम्। केन प्रकारेण इति चेत् यथा श्रुतं, भवान् यथा श्रुतवान् अस्ति तथा। कथं श्रुतवान् अस्ति? किञ्चित् पूर्वं नारदः आगतवान् आसीत्। नारदः यदा आगतवान् प्रथमं तं पृच्छति, कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् इत्यादि क्रमेण वाल्मीकिः प्रश्नं पृच्छति। तदा नारदः तम् उद्दिश्य रामायणस्य कथाम् उक्तवान् भवति। भवतः श्रुतमस्ति रामायणं, यथा श्रुतम् इदानीं व्याक्रियताम्। नारदः यदा उक्तवान् कदाचित् सः गद्यरूपेण उक्तवान् स्यात्। भवता इदानीं केन प्रकारेण करणीयम्? अनया भारत्या छन्दोमय्या वाण्या व्याक्रियतामिति व्याहृत्य उक्त्वा, व्याहरति वदति, व्याहृत्य सः अन्तरधात्, सः अदृश्यः जातः, अन्तरधात् अन्तर्हितः बभूव। तर्हि एकवारं पश्यन्तु। ततः परमहर्षेण महर्षिणा, अतीव सन्तुष्टेन महर्षिणा वाल्मीकिना विधिवत् अभ्यर्चितः, यथा विधि पूजितः परमेष्ठी ब्रह्मा, मध्यलोकेऽपि स्ववृत्तं प्रकाशयितुं किल, भूलोके अपि स्ववृत्तं प्रकाशयितुम् इव। वस्तुतः किल इत्यस्य अर्थः नास्ति कोऽपि, तदर्थमेव भवन्तमेव उपतिष्ठमानया, भवतः समीपे उपस्थितया, अनया भारत्या नाम छन्दोमय्या भारत्या इत्यर्थः। तदा रामचरितं यथा श्रुतं, यथा श्रुतवान् तथैव व्याक्रियताम् विरच्यताम् इति व्याहृत्य उक्त्वा सः अन्तरधात् तिरोहितः बभूव। ज्ञाताः सर्वे शब्दाः? इदानीम् एकवारं गद्यं वेगेन पठन्तु पश्यामि। व्याहृत्य उक्त्वा, व्याहरति वदति इत्यर्थः। व्याक्रियताम् विरच्यताम्, रामायणं विरच्यताम्, रामायणस्य रचनं करोतु। कर्मणि प्रयोगः अस्ति, रामायणं व्याक्रियताम्, रामायणं व्याकुरु यदि कर्तरि प्रयोगम् इच्छति, रामायणं व्याकुरु, रामायणं व्याक्रियताम् विरच्यताम्। बहवः अर्थाः सन्ति, तद् अत्र विशिष्य न उक्तम्, अस्ति कोऽपि अर्थः परमेष्ठी शब्दस्य द्रष्टव्यः। प्रकृतं तु ब्रह्मा इति अर्थः गृह्यताम्। इदानीं किञ्चित् वेगेन गद्यं पठनीयं, दीर्घं दीर्घम् अहं पठामि, भवन्तः पठन्तु। ततः परमहर्षेण महर्षिणा विधिवदभ्यर्चितः परमेष्ठी मध्यलोकेऽपि स्ववृत्तं प्रकाशयितुं किल, भवन्तमेवोपतिष्ठमानयानया भारत्या रामचरितं यथा श्रुतं व्याक्रियताम् इति व्याहृत्यान्तरधात्। गद्यमपि सुन्दरमस्ति इति अनुभूयते। इदानीम् उक्त्वा गतवान्,
भवता श्रीमद्रामायणं रचनीयम् इति उक्तवान्। वाल्मीकिः रचितवानेव। तदेव कविः वदति, अथ सरसिजयोनेराज्ञया रामवृत्तं करबदरसमानं प्रेक्ष्य दृष्ट्या प्रतीच्य शुभमतनुतकाव्यं स्वादुरामायणाख्यं मधुमयफणितीनां मार्गदर्शी महर्षिः। अथ सरसिजयोनेः आज्ञया रामवृत्तं करबदरसमानं प्रेक्ष्य दृष्ट्या प्रतीच्य शुभम् अतनुत काव्यं स्वादु रामायणाख्यं मधुमयफणितीनां मार्गदर्शी महर्षिः। अथ अनन्तरं महर्षिः रामायणनामकं काव्यं रचितवान् इति तात्पर्यम्। किमर्थं रचितवान् इति चेत् आज्ञां कृत्वा गतवान्। कः? ब्रह्मा। ब्रह्मा इत्यर्थे अस्मिन् श्लोके कं शब्दं वदति? सरसिजयोनेः आज्ञया। ब्रह्मा इत्यर्थ तृतीय शब्दः आगतः इदानीं, नाम अम्भोजभूः परमेष्टि, इदानीं सरसिजयोनिः। योनिः उत्पत्तिस्थानं। कमलसम्भवः ब्रह्मा अस्ति। विष्णोः नाभिकमलात् प्रथमं कमलमागतं, तस्मिन् कमले सः ब्रह्मा उत्पन्नः आसीत्। अतः सरसिजयोनेः आज्ञया, ब्रह्मणः आज्ञया रामवृत्तं सः कथं दृष्टवान् इति चेत् करबदरसमानम्। हस्तस्य मध्ये एकं बदरफलं, बदरफलम् इत्युक्ते किं वक्तव्यम्? आमलकं न, बदरीफलम् इत्येव उच्यते। बदरफलं लघुफलं भवति तत्। हस्ते एकं फलमस्ति चेत् पूर्णतया द्रष्टुं शक्यते। अधोभागः यद्यपि किं न दृश्यते, किञ्चित् एवं करोति चेत् सर्वं द्रष्टुं शक्यते किल। अतः करे स्थितं बदरफलं करबदरम् अस्ति। करबदरं वयं पूर्णतया वीक्षितुं शक्नुमः। तथैव वाल्मीकिः श्रीरामस्य चरितं सर्वं करतल आमलकमिव, अत्र आमलकशब्दः नास्ति, करबदरमिव, करबदरमिव सः सर्वं दृष्टवान्। कया दृष्ट्या इति चेत् प्रेक्ष्यदृष्ट्या प्रतीच्य। प्रतीची दृष्टिः नाम योगदृष्टिः। योगदृष्टिः, योगदृष्ट्या सः दृष्टवान्। योगदृष्टिः नेत्रनिमीलनं करोति चेत् सः साक्षात् रामचरित्रं द्रष्टुं शक्नोति। रामः वनं गतवान्, रावणं मारितवान्, सर्वं सः द्रष्टुं शक्नोति। अतः प्रतीच्या दृष्ट्या रामायणं सर्वं, रामवृत्तं, रामस्य चरितं सर्वमपि सः दृष्टवान्। कथम् इति चेत् करबदरसमानं, करतले विद्यमानं बदरफलमिव सः प्रतीच्या दृष्ट्या दृष्टवान्। दृष्ट्वानन्तरं सः किं कृतवान् इति चेत् शुभं रामायणाख्यं काव्यं, रामायणाख्यं, रामायणनामकम्, आख्या नाम नाम इत्यर्थः। रामायणनामकं काव्यं कीदृशं काव्यम् इति चेत् स्वादु अत्यन्तं मधुरं काव्यं। स्वादु रामायणाख्यं काव्यं सः शुभं मङ्गलकरं काव्यमपि सः अतनुत रचितवान्। सः कः रचितवान्? महर्षिः। कः महर्षिः? अन्तिमा पङ्क्तौ अस्ति, मधुमयफणितीनां मार्गदर्शी महर्षिः। फणितिः इत्यस्य अर्थः वचनम् इत्यर्थः। फणितिः वचनं। मधुमयफणितयः, मधुमयानि वचनानि। मधु कीदृशं भवति? मधु हनि कथं भवति? मधुरं भवति किल। अतः मधुमयफणितिः, मधुमयं वचनं कथं भवेत् इति लेखनीयं चेत् मार्गदर्शकः आवश्यकः अस्माकं। मार्गदर्शी कः अस्ति इति चेत् वाल्मीकिः अस्ति। मधुरतमवचनानां निर्माणं कथं करणीयम् इति विषये वाल्मीकिः मार्गदर्शी अस्ति। अतः सः मधुमयफणितीनां मार्गदर्शी अस्ति। मधुमयफणितीनां नाम
मधुमय वचनानाम् अत्यन्तं मधुराणां वचनानां प्रणितिः वचनं प्रणितीनां प्रणिति शब्दः स्त्रीलिङ्गे अस्ति वचनानां मार्गदर्शी महर्षिः नाम वाल्मीकिः इत्यर्थः वाल्मीकिः रामवृत्तं रचितवान् इदानीम् अन्वयं वदामि एकवारं पश्यन्तु अथ अनन्तरं सरसिजयोनेः आज्ञया ब्रह्मणः आज्ञया रामवृत्तं श्रीरामस्य चरित्रं सर्वमपि प्रतीच्या दृष्ट्या प्रेक्ष्य योगदृष्ट्या दृष्ट्वा कथं करबदरसमानं दृष्ट्वा करतले विद्यमानं बदरफलमिव दृष्ट्वा मधुमयपणितेनां मार्गदर्शी महर्षिः मधुमयवचनानां मार्गदर्शकः महर्षिः वाल्मीकिः रामायणाख्यं काव्यं रामायणनामकं शुभं मङ्गलं काव्यं स्वादु अत्यन्तं मधुरं काव्यं सः अतनुत निर्मितवान् तनुते तन्वाते तन्वते इत्यस्ति तस्य लङ्लकारे अतनुत निर्मितवान् इत्यर्थः अन्वयः ज्ञातो वा अज्ञातः कोऽपि शब्दः अस्ति वा प्रश्नः अस्ति प्रश्नः अस्ति नास्ति योगदृष्टिः प्रतीच्या दृष्ट्या योगदृष्ट्या दृष्ट्वा स्वादु अत्यन्तं मधुरं स्वादु रामायणाख्यं स्वादु रामायणाख्यं मधुरं रामायणनामकं काव्यं रचयामास नपुंसकलिङ्गस्य रामायणाख्यं काव्यं काव्यस्य विशेषणं स्वादु स्वादुनि स्वादूनि नपुंसकलिङ्गरूपं भवति स्वादु स्वादु अम्बु अम्बुनि अम्बूनि वस्तु वस्तूनि वस्तूनि तद्वदेव स्वादु इति द्वितीयाविभक्ति एकवचनं समापनीयं समयः भवति चेत् नो चेत् एकं पद्यं कुर्मः यथा वदति तथा अस्तु एकवारम् इदानीं पठामः एतद् चम्पूरामायणस्य सुन्दरम् एकं पद्यमस्ति इदं पद्यं मम अपेक्षा अस्ति चम्पूरामायणकक्षाम् आगतवन्तः भवन्तः अहं प्रायशः 25 श्लोकान् पाठयामि इति मन्ये 10 श्लोकाः वा भवतां कण्ठे भवन्तु अनन्तरम् अभ्यासं कुर्वन्तु इदानीमेव करणीयमिति नास्ति अथ सरसिजयोनेराज्ञया रामवृत्तम् करबदरसमानं प्रेक्ष्य दृष्ट्या प्रतीच्य शुभमतनुतकाव्यं स्वादु रामायणाख्यं मधुमयफणितीनां मार्गदर्शी महर्षिः मध्ये किञ्चिदहं वक्तुं विस्मृतवान् ब्रह्मा आगतवान् भवति सः वाल्मीकिः ब्रह्मणः पुरतः एव विषयम् उपस्थापयति मम मुखात् अद्य एकं वचनं निर्गतम् एतत् किं कारणम् अहं न चिन्तितवानेव तस्मै व्याधाय शापः दातव्यः इति अहं न चिन्तितवानेव तथापि मम मुखात् एकं वाक्यं निर्गतं मानिषादप्रतिष्ठाम् इत्यस्ति किल मम मुखात् शापवाक्यं निर्गतम् इति कथम् इति अहम् अतीव दुःखितः अस्मि इति वदति तदा ब्रह्मा वदति इदं शापवाक्यं नास्ति इदम् अस्ति मङ्गलपद्यम् अस्ति मङ्गलसूचकं पद्यम् इदमस्ति अनेन छन्दसा एव भवान् रामायणं रचयतु इति वदति कथम् एतद् मङ्गलपद्यं निषादम् उद्दिश्य शापः उक्तः नाम निषाद प्रतिष्ठां मा अगमः इति अहम् उक्तवान् अस्मि इति तदा ब्रह्मा वदति इत्युक्ते सः अन्यम् अर्थं वदति तथा न श्लेष इत्युक्तवान् किल ब्रह्मणः कथनानुसारम् इदं तु मङ्गलाशासनपरं पद्यमस्ति कथमस्ति इति चेत् सः वदति मा निषाद इति शब्दद्वयं न मानिषाद एकः एव शब्दः मानिषाद मा नाम माधवशब्दं श्रुतवन्तो वा मायाः धवः माधवः लक्ष्म्याः पतिः किल माधवः अतः मा नाम का लक्ष्मीः मा निषीदति अस्मिन्निति मानिषादः लक्ष्मीः कुत्र तिष्ठति विष्णौ तिष्ठति
विष्णोः हृदये निवासिनी अस्ति किल, अतः मानिषादशब्दस्य कः अर्थः? श्रीमन्नारायणः इत्यर्थः। मा निषाद इति न, मानिषाद इति एकः शब्दः। मानिषाद त्वं शाश्वतीः समाः प्रतिष्ठाम् अगमः। मा अगमः न, दीर्घकालपर्यन्तं भवान् उत्कर्षं प्राप्नोतु। हे मानिषाद शाश्वतीः समाः त्वं प्रतिष्ठाम् अगमः प्राप्नोतु। किमर्थम् इति चेत् यत् यस्मात् कारणात् क्रौञ्चमिथुनात् एकं काममोहितम् अवधीः। क्रौञ्च शब्दस्य राक्षसः इत्यर्थः। कृञ्चा शब्दस्य कैकसी इत्यर्थः। रावणस्य माता आसीत्, तस्याः नाम कैकसी इति। तस्याः पुत्रः रावणः क्रौञ्चः। रावणस्य पत्नी मन्दोदरी। अतः क्रौञ्चमिथुनं नाम मन्दोदरी रावणश्च। तन्मध्ये रावणः काममोहितः आसीत्। काममोहितः सः सीतायाः विषये मनः कृतवान्। अतः काममोहितम् एकं राक्षसं रावणं यस्मात् कारणात् भवान् मारितवान् अस्ति, तस्मात् कारणात् भवान् शाश्वतं दीर्घकालपर्यन्तम् उत्कर्षमेव प्राप्नोतु। इदं शापवाक्यं किम्? इदं तु मङ्गलपद्यमस्ति। अतः ब्रह्मा उक्तवान् अस्ति, मानिषाद, हे श्रीमन्नारायण, त्वं शाश्वतीः समाः बहूनि वर्षाणि यावत् प्रतिष्ठाम् अगमः, मागमः न अगमः प्राप्नोतु। किमर्थमिति चेत् यस्मात् कारणात् क्रौञ्चमिथुनात्, राक्षसमिथुनात् काममोहितम् एकं रावणम् अवधीः मारितवान्। एवं विवरणं कृतवान् अस्ति। तदनन्तरं तेन छन्दसा एव वाल्मीकिः रचितवान् इति अग्रे। एवं तु पृच्छतु भगिनि। आम्, वीक्ष्य, ईक्षते, प्र उपसर्ग ईक्षते इति। ईक्षते इति श्रुतवती किल, प्रेक्ष्य, प्रेक्षते इति भवति। केवलम् ईक्षते चेत् ईक्षित्वा इति भवति। लेपो प्र उपसर्गः अस्ति, प्रेक्ष्य इति भवति। अनन्तरम् अग्रे प्रतीची दृष्टिः, योगदृष्टिः इत्यर्थः। प्रतीची दृष्टिः, योगदृष्ट्या दृष्ट्वा। मानिषाद, मायां मा निषीदति अस्मिन् इति मानिषादः। निषीदति, उपविशति, तिष्ठति इत्यर्थः। लक्ष्मी यत्र तिष्ठति सः इत्यर्थः। मानिषाद विष्णुः इत्यर्थः। निषीदति, उपविशति, तिष्ठति इत्यर्थः। अग्रे पञ्चनिमेषान् कुर्मः वा? पञ्चनिमेषान् अस्तु। अग्रे येनं प्रबन्धं प्रयोक्तुं कः समर्थ इति चिन्तामुपगतवति सति भगवति वाल्मीकौ। येनं प्रबन्धं प्रयोक्तुं कः समर्थः इति चिन्ताम् उपगतवति सति भगवति वाल्मीकौ। सत्सप्तमी प्रयोगः, वाक्यं न समाप्तं। रचितवान्, रामायणरूपं काव्यं तु रचितवान्। तस्य प्रयोगः करणीयः किल। प्रयोगः नाम कस्यचित् पुरतः तस्य पाठनं करणीयं, तदन्यैः वाचनीयं, तत्सर्वं करणीयं। तद् कः एतत् सर्वम् अवगत्य ज्ञातुं पठितुं शक्नोति? सामान्यं 10 श्लोकात्मकम् एकं पद्यकाव्यमेव वयं कण्ठस्थीकर्तुं न शक्नुमः। एवं सति येनं प्रबन्धं 24 श्लोकसहितं येनं प्रबन्धं प्रयोक्तुं नाम पाठयितुं पठितुं कः समर्थः इति तस्य चिन्ता अभवत्। बहवः कवयः भवन्ति, कवीनां सा एव चिन्ता, अहं तु बहु प्रयत्नेन लिखामि, कः पठति इति। तत्रापि संस्कृतज्ञाः बहवः वदन्ति, अहं बहु प्रयत्नेन मम जीवने श्रमं व्यर्थीकृत्य एतादृशं काव्यं लिखितवान्, कोऽपि न पठति इति वदन्ति। वाल्मीकिः किं कृतवान्? एतादृशं काव्यं रचितवान्, तस्य प्रयोगः करणीयः।
कः समर्थः इति चिन्तां सः उपगतवान् प्राप्तवान् यदा सः प्राप्तवान् तदा एनं प्रबन्धं प्रबन्धः नाम अत्र काव्यम् इत्येव अर्थः रामायणरूपं काव्यं प्रबन्धं प्रयोक्तुं नाम पाठयितुं कः समर्थः इति सः चिन्ताम् उपगतवान् एवं चिन्ताम् उपगतवती सती भगवती वाल्मीकौ संशय उत्पन्नः तस्य मनसि चिन्ता उत्पन्ना साक्षात् परिहारः पुरतः गोचरः अभवत् कः इति चेत् उपागतौ मिलितपरस्परोपमौ बहुश्रुतौ श्रुतिमधुरस्वरान्वितौ विचक्षणौ विविधनरेन्द्रलक्षणौ कुशीलवौ कुशलवनामधारिणौ उपागतौ मिलितपरस्परोपमौ बहुश्रुतौ श्रुतिमधुरस्वरान्वितौ विचक्षणौ विविधनरेन्द्रलक्षणौ कुशीलवौ कुशलवनामधारिणौ कुत्रापि सन्धिरेव नास्ति सर्वे शब्दाः पृथक् पृथक् एव सन्ति पश्यतु अनन्तरं यदा एवं चिन्तयन् आसीत् तदा एव पुरतः द्वौ आगतौ उपागतौ आगतौ द्वौ आगतौ उपागतौ कौ कुशलवौ आगतौ एतावता श्रीरामः सीतापरित्यागं कृतवान् अस्ति सीता वाल्मीकिः आश्रमं गतवती अस्ति तत्र लवकुशौ जन्म प्राप्तवन्तौ प्रायः 8 वर्षीयौ तौ स्तः तत्सर्वं जातमस्ति एतावता तौ वाल्मीकेः आश्रमे स्थितौ कुशलवौ इदानीं तत्र आगतौ उपागतौ कुशलवनामधारिणौ कुशलवः इति नाम ययोः स्तः नामनि तादृशौ आगतौ तौ च मिलितपरस्परोपमौ एकं विशेषणं वदति परस्परोपमा मिलति लवः कथमस्ति इति चेत् कुशः इव अस्ति लवस्य मुखचिह्नानि कुशे दृश्यन्ते कुशस्य चिह्नानि लवे दृश्यन्ते अतः मिलितपरस्परोपमौ ट्विन्स् कदाचित् जायन्ते चेत् भवन्तः दृष्टवन्तः स्युः यथा भ्राता अस्ति तथैव भगिनी भवति भगिनी यथा अस्ति तथैव भ्राता भवति द्वौ भ्रातरौ चेत् तत्रापि इत्युक्ते अनेकानि लक्षणानि परस्परं सम्मिलन्ति अतः मिलितपरस्परोपमौ ययोर्मध्ये परस्परम् उपमा सम्मिलिता अस्ति सादृश्यम् अत्यन्तं सम्मिलितमस्ति तादृशौ मिलितपरस्परोपमौ तौ च बहुश्रुतौ श्रुतं नाम शास्त्रम् इत्यर्थः बहूनि शास्त्राणि एतावता श्रुतवन्तः वाल्मीकेः शिष्यौ खलु वाल्मीकिः पाठयन् अस्ति यद्यपि बालौ तथापि बहुशास्त्रज्ञौ बहुश्रुतौ शास्त्रज्ञानं सम्यगेव अस्ति तादृशौ बहुश्रुतौ तथैव अन्यदेकं विशेषणमस्ति श्रुतिमधुरस्वरान्वितौ तयोः कण्ठः कीदृशः इति चेत् श्रुतिमधुरः अत्यन्तं मधुरः कण्ठः गायतः चेत् श्रोतव्यमिति इच्छा भवति काकध्वनिः न अस्माकमिव अतः ते श्रुतिमधुरस्वरेण अन्वितौ श्रुतिमधुरस्वरान्वितौ तादृशौ कुशीलवौ कुशीलवशब्दस्य गायकौ इत्यर्थः कुशीलवौ नाम किमिति चेत् कुशलवनामधारिणौ तद् भोजराजः कीदृशान् शब्दान् समीपे आनयति पश्यतु स वक्तुं शक्यमासीत् किल गायकौ कुशलवनामधारिणौ इति वक्तुं शक्यमासीत् स किं कृतवान् कुशीलवौ कुशलवनामधारिणौ एतादृशौ द्वौ गायकौ पुरतः आगतवन्तौ कुत्र पाठयामि इति चिन्तयन् आसीत् रामायणं तावति काले पुरतः एतौ द्वौ आगतौ अतः तर्हि यदा सः चिन्तां प्राप्तवान् तदा मिलितपरस्परोपमौ अन्वयं वदनस्मि मिलितपरस्परोपमौ बहुश्रुतौ श्रुतिमधुरस्वरान्वितौ विचक्षणौ विचक्षणौ अत्यन्त बुद्धिमन्तौ विचक्षणः विचक्षणौ तथैव विविधनरेन्द्रलक्षणौ विविधानि नरेन्द्रलक्षणानि तयोः शरीरे दृश्यते तत्र शङ्खा चक्र इत्यादिकं भवति इति वदन्ति किल हस्तसामुद्रिकाशास्त्रमस्ति भिन्नभिन्नशास्त्रेषु एवं वदन्ति आजानबाहुत्वं सर्वं चक्रवर्तिलक्षणम्
अतः एतयोः शरीरे कीदृशं लक्षणमस्ति चेत् विविधनरेन्द्रलक्षणानि सन्ति. राजलक्षणानि सन्ति. नरेन्द्र राजा. विविधराजलक्षणसहितौ विविधनरेन्द्रलक्षणौ कुशलवनामधारिणौ कुशः इति लवः इति नाम धृतवन्तौ कुशलवनामधारिणौ कुशीलवौ द्वौ गायकौ उपागतौ आगतवन्तौ. अतः वाल्मीकेः चिन्ता परिहृता अभवत्. सर्वे शब्दाः ज्ञाताः वा? उपागतौ मिलितपरस्परोपमौ बहुश्रुतौ श्रुतिमधुरस्वरान्वितौ विचक्षणौ अतिबुद्धिमन्तौ इत्यर्थः. विचक्षणौ विविधनरेन्द्रलक्षणौ विविधानि नरेन्द्रलक्षणानि ययोः सन्ति तादृशौ इत्यर्थः. कुशीलवौ गायकौ किं नामकौ? कुशलव नामधारिणौ नामकौ इत्यर्थः. ज्ञातं? पठामः एकवारम्. उपागतौ मिलितपरस्परोपमौ बहुश्रुतौ श्रुतिमधुरस्वरान्वितौ विचक्षणौ विविधनरेन्द्रलक्षणौ कुशीलवौ कुशलवनामधारिणौ एतौ मुनिः परिगृह्य स्वां कृतिम् अपाठयत्. तौ पुनः इतस्ततो गायमानौ दृष्ट्वा रामः प्रहृष्टमनाः स्वभवनमानीय भ्रातृभिः परिवृतो निजचरितं गातुम् अन्वयुङ्क्त. एतौ मुनिः परिगृह्य स्वां कृतिम् अपाठयत्. तौ पुनः इतस्ततः गायमानौ दृष्ट्वा रामः प्रहृष्टमनाः स्वभवनम् आनीय भ्रातृभिः परिवृतः निजचरितं गातुम् अन्वयुङ्क्त. सो मुनिः किं कृतवान्? तौ द्वौ बालौ परिगृहीतवान्, स्वीकृतवान्. एतदर्थं रामायणं पाठयामि इति कृत्वा तौ परिगृहीतवान्. परिगृह्य स्वीकृत्य स्वां कृतिं रामायणनामिकां स्वां कृतिं स्वकीयां रचनां सः अपाठयत्. सम्यक् पाठितवान्. अल्पेन कालेन तौ बालौ सर्वं रामायणं कण्ठस्थं कृतवन्तौ. स्वां कृतिम् अपाठयत्. तौ पुनः इतस्ततः गायमानौ दृष्ट्वा. लघूनां बालानाम् अभ्यासं भवन्तः जानन्ति. आरम्भे यथा आदौ वर्षद्वयं वर्षत्रयं वर्षचतुष्टयं तदा भवति यत्किञ्चित् जानन्ति सर्वत्र प्रदर्शयितुम् इच्छन्ति. प्रथमवारं शालां गत्वा आगच्छन्ति, अद्य शालायाम् एतत् पाठितम् इति बहु सन्तोषेण वदन्ति. यदा ज्येष्ठाः भवन्ति गायति इत्युक्ते चेदपि न गायन्ति अस्ति, किन्तु बालाः यदा भवन्ति तेषां स्वभावः कः इति चेत् यज्ञातं सर्वत्र गायन्ति. अतः इदानीम् एतौ कुशलवौ इतस्ततः चलन्तौ तत्र यत्र कुत्रापि गत्वा गायमानौ स्तः. एकमाश्रमं गतवन्तः, अत्र गीतम् अन्यत्र गीतवन्तः, एवं सर्वत्र इतस्ततः गायमानौ जातौ. अतः सर्वत्र विचारस्य प्रचारः जातः. वाल्मीकेः आश्रमे द्वौ बालकौ स्तः, बहु सम्यक् रामायणं गायतः इति वार्ता जाता. रामः अन्येषां मुखात् एतां वार्तां श्रुतवान्, किन्तु तौ द्वौ एव मम पुत्रौ इति रामः न जानाति. एतौ पुनः इतस्ततौ गायमानौ दृष्ट्वा, अत्र तत्र इति इतस्ततः गायमानौ दृष्ट्वा रामः तस्य सन्तोषः अभवत्. मम कथां गायति, तस्य सन्तोषः अभवत्. प्रहृष्टमनाः जातः रामः. सः प्रहृष्टमनाः तं किं कृतवान्? तर्हि मम गृहमेव आगच्छन्तु इति तौ द्वौ बालौ कदाचित् गृहम् आहूतवान्. स्वभवनम् आनीय, अनन्तरम् अहम् एकः एव शृणोमि चेत् न पर्याप्तं. भ्रातरः सन्ति, लक्ष्मणः भरतः शत्रुघ्नः इत्यादीन् सर्वान् आहूय भ्रातृभिः परिवृतः सन् अनन्तरम् एतद् रामायणं गातुम् अन्वयुङ्क्त, अनुयोगं कृतवान्, नियोगं कृतवान्, आज्ञां कृतवान्. अतः तयोः मुखात् रामायणं श्रोतुं रामः तौ स्वभवनम् आनीय
ಭ್ರಾತೃಭಿः ಸಹ ಉಪವಿಶ್ಯ ಆದಿಷ್ಟವಾನ್ इति तात्पर्य एतौ मुनिः परिगृह्य एतौ नाम कुशलवौ मुनिः वाल्मीकिः परिगृह्य स्वीकृत्य स्वां कृतिम् अपाठयत् तौ पुनः इतस्ततः गायमानौ इतस्ततः अत्र तत्र इति एवं गायन्तौ तौ दृष्ट्वा रामः प्रहृष्टमनाः रामस्य मनः अत्यन्तं प्रहृष्टम् अभवत् ಈ ಮನಸ್ ಸಕಾರಾಂತ ಶಬ್ದ अस्ति चेत् ಪ್ರಹೃಷ್ಟಮನಾಃ इत्यस्ति किन्तु एकवचनं प्रहृष्टं मनः यस्य सः प्रहृष्टमनाः महत् तपः यस्य सः महातपाः इति भवति महातपाः किन्तु एकवचनं प्रहृष्टमनाः एकवचनं प्रहृष्टमनाः रामः स्वभवनम् आनीय स्वस्य राजभवनम् आनीयतौ आनीय भ्रातृभिः परिवृतः लक्ष्मण शत्रुघ्न भरतैः परिवृतः आवृतः सन् सः निजचरितं स्वचरितं संस्कृते निजशब्दस्य स्वकीयम् इत्यर्थः निजचरितं गातुम् अन्वयुङ्क्त नियोगं कृतवान् आदिष्टवान् इत्यर्थः प्रहृष्टमनाः सन्तुष्टमनाः हर्षः एव हृष्टः इति रूपं भवति प्रहृष्टमनाः स्वभवनम् आनीय निजचरितं गातुं स्वस्य चरितमेव गातुं सः अन्वयुङ्क्त अनुयुक्तवान् परिवृतः सराउण्डेड् बै परिवृतः सन् भातृभिः आवृतः सन् इत्यर्थः परिवृतः स्वां स्वकीयां कृतिं स्वां कृतिं इस् ओन् स्वां कृतिं सः तदेव उक्तवान् मनस्सु शब्दः अस्ति प्रहृष्टं मनः यस्य सः इट् बिकम्स् प्रहृष्टमनाः शब्दः कथम् इति चेत् प्रहृष्टमनाः प्रहृष्टमनसौ प्रहृष्टमनसः प्रहृष्टमनसः इति बहुवचनम् एकवचने प्रहृष्टमनाः इति रूपं भवति दुर्वासशब्दः दुर्वासाः दुर्वाससौ दुर्वाससः पुरूरवस् शब्दः अस्ति पुरूरवाः पुरूरवसौ पुरूरवसः चन्द्रमाः किन्तु सकारान्तशब्दः एषः इत्युक्ते अत्रापि प्रहृष्टमनः चन्द्रमस्यैव चन्द्रमाः चन्द्रमसौ चन्द्रमसः सत्यं चन्द्रमस्य शब्दः इव एकमेव पुनः लघु एकम् इत्युक्ते अनन्तरं साक्षात् एतस्य आरम्भः भवति रामायणस्य अतः एतत् पद्यं केवलं पठामि छन्दोमयीनां निलयस्य वाचाम् अन्ते वसन्तौ मणिपुङ्गवस्य एतौ कुमारौ रघुवीरवृत्तम् यथा क्रमं गातुमुपाक्रमेताम् छन्दोमयीनां निलयस्य वाचाम् अन्ते वसन्तौ मुनिपुङ्गवस्य एतौ कुमारौ रघुवीरवृत्तं यथा क्रमं गातुम् उपाक्रमेताम् अस्मिन् पद्ये अधिकं किमपि नास्ति वाल्मीकेः शिष्यौ मुनिपुङ्गवस्य अन्ते वसन्तौ अन्तेवासी नाम शिष्यः इत्यर्थः अन्ते वसन्तौ नाम अन्तेवासिनौ शिष्यौ इत्यर्थः कस्य शिष्यौ इति चेत् छन्दोमयीनां वाचां निलयस्य वाल्मीकिः छन्दोमयीनां वाचां निलयः इत्युक्ते तावत्पर्यन्तं छन्दोमयानि वचनानि एव नासन् अतः छन्दोमयानां सर्वेषां वचनानां निलयः नाम वासस्थानं वयं गृहे निवसामः किल निलयः अस्माकं निलयः श्रीनिलयः किमपि वयं नाम स्थापयामः निलयः नाम वासस्थानम् इत्यर्थः छन्दोमयीनां वचनानां निलयः कः इति चेत् वाल्मीकिमहर्षिः अतः छन्दोमयीनां वाचां निलयस्य मुनिपुङ्गवस्य अन्ते वसन्तौ नाम शिष्यौ एतौ कुमारौ कौ तौ कुशलवौ तौ इदानीं रघुवीरवृत्तं रघूणां वीरः कः श्रीरामः श्रीरामस्य वृत्तं नाम चरित्रं श्रीरामस्य चरित्रं यथाक्रमं गातुं यथा श्रुतमस्ति तेनैव क्रमेण यथाक्रमं गातुम् उपाक्रमेताम् आरब्धवन्तौ अतः रामस्य चरितं गातुम् आरब्धवन्तौ कुशलवौ कौ कुशलवौ इति चेत् वाल्मीकेः अन्तेवासिनौ वाल्मीकेः अन्तेवासिनौ इति शब्दं कथं वदति कविः छन्दोमयीनां वाचां निलयस्य मुनिपुङ्गवस्य अन्ते वसन्तौ
वाल्मीकेः शिष्यौ एतौ कुमारौ यथाक्रमं रघुवीरवृत्तं गातुम् उपाक्रमेत। पुनः एकः विषयः मया वक्तव्यः अस्ति, स्मारणीयः अस्ति। वयं संस्कृतभारत्यामपि बहुवारं वदामः, अस्माकं कुत्र कष्टं संस्कृते इति चेत् द्विवचनमस्ति चेत् कष्टम् इति वयं वदामः न वा। द्विवचनमस्ति चेत् क्रियापदं कथं प्रयोक्तव्यम् इत्यादि इत्यादि न ज्ञायते इति। अत्र पश्यन्तु, बहुत्र द्विवचनप्रयोगः अस्ति, तथापि बहु सम्यक् तत्र पद्ययोजनं कृत्वा समस्या एव यथा नास्ति तथा कृतवान् अस्ति। इदानीम् अत्र पश्यन्तु, गातुमुपाक्रमेताम्, क्रमेताम् इति द्विवचनं, द्विवचनमस्ति, तदनुसारं सर्वम् एतौ कुमारौ कीदृशौ इति चेत् अन्ते वसन्तौ। अन्ते वसन्तौ एतौ कुमारौ रघुवीरवृत्तं गातुम् उपाक्रमेताम्। छन्दोभङ्गः नास्ति, बहु सम्यक् छन्दसि योजयित्वा द्विवचनं कृतवान् अस्ति। बहुत्र तादृशप्रयोगाः सन्ति, एकवारं पठित्वा समापयामः। छन्दोमयीनां निलयस्य वाचाम् अन्ते वसन्तौ मुनिपुङ्गवस्य एतौ कुमारौ रघुवीरवृत्तम् यथाक्रमं गातुमुपाक्रमेताम्। वाल्मीकेः शिष्यौ इति वक्तव्यं। वाल्मीकिः इत्यर्थे सः एकं शब्दं प्रयुक्तवान् अस्ति, छन्दोमयीनां वचनां निलयः। वाचाम् इत्यस्ति किल, वचनानां, वाक् वाचो वाचः इति शब्दः स्त्रीलिङ्गे, षष्ठी बहुवचनं। छन्दोमयानां वचनानां वासस्थानं वाल्मीकिः इत्युक्ते वाल्मीकिः एव छन्दोमयरचनाम् आरब्धवान्। अतः छन्दोमयवचनानां वासस्थानं किं कः इति चेत् वाल्मीकिमहर्षि। तस्य वाल्मीकेः महर्षेः शिष्यौ इत्यर्थः। पुङ्गवः श्रेष्ठः इत्यर्थः। वस्तुतः पुङ्गवशब्दस्य पुमान् गौः पुङ्गवः वृषभः इत्यर्थः, किन्तु तत्र श्रेष्ठः इत्यर्थः। क्रमेत इति शब्दः अस्ति किल, आरब्धवन्तौ इत्यर्थः। उपाक्रमते आरम्भं करोति इत्यर्थः। स उपाक्रमेते, उपाक्रमते एकवचन, उपाक्रमते तद् लङ्लकार अस्ति। उपाक्रमेत उपाक्रमेताम् इति द्विवचनमस्ति। क्रमुपादविक्षेपे धातु। उपक्रमते क्रमण आरम्भं करोति इत्यर्थः। समापयामः।